Dear Agastya Murali is reciting Bhagavad Gita slokas now. Start. सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा तव पापेभ्यो मोक्षयिष्यामि मा शुचः। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। यत्र योगेश्वरः यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिः नित्यं मम अनन्यचिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्मफलहेतुर्भुः मा ते सङ्गोऽस्त्वकर्मणि।